संस्थिता पुत्रिकां तमात्मजां तां पायात् सर्वे श्रीलक्ष्मीम्। पुत्री तो अहमपि न इच्छामि मातः, तस्या पालन पोषणे च मदीय धन व्ययः एव, धनार्जने न स्यात् किमपि सहायम्। उचितमेव तव वाक्यं वत्स, अस्माकं वंशकीर्तिस्तु दूरे एव। अपि च वंशवर्धनं रक्षणं मातुः नैव शक्यं, किमर्थं तस्य पोषणम्? एवं चेत् इयं बाला गृहे न भवेदेव। तातः किं कर्तव्यम् अधुना? भवतः वदतु न सिद्धः भवेत्। मया कश्चित् उपायः चिन्तितः। कथय कथय। महादयतु भवान्, परन्तु सा संविता न जानीयात्, सर्वं रहस्यं स्यात्। अवगतं नु? वत्स, श्रूयतम्। नैव, नियतां नाम सा। मया बहुवारम् उच्यते यत् तया सह मम न कोऽपि सम्बन्धः, तस्याः मुखदर्शनमपि अहं न इच्छामि। भवता नागम्यते चेत् मया एव गम्यते चिकित्सालयं प्रति। गच्छ गच्छ, किन्तु तया सह गृहप्रवेशः न कर्तव्यः। आं संहिते, अमनुष्यवाक्यम् उचितमेव। यदि त्वया अत्र निवासः कर्तव्योऽस्ति तर्हि तया सह नैव शक्यः। सावधानेन शृणु, अनया सह आगम्यते चेत् अस्य प्राणानां हरिष्यामि। कुलघातिनी वरा किम्? किं करवाणि? ओ वैद्येन औषधं तु प्रदत्तमस्ति, किन्तु अनया सह गृहं प्रति गमनं नैव शक्यं। किम् एनाम् अनाथालये रक्षेयम्? नहीं नहीं, ननु मयि जीविते अनया अनाथालये वाप्यम्? परन्तु नान्यः उपायः, सम्प्रति अनाथालयः एव मे शरणम् आशास्थानं च।
अयि भो संगीते कुत्र अस्ति इयं वार्तां पश्यतु पठतु च तवापि प्रमोदः जायत का सा वार्ता यया तव मनसि एतावान् आनन्दः सञ्जातः शृणु त्रिपुराराज्यस्य एकस्मिन् अनाथालये निवसन्ति काचित् तरुणी पादकन्दुकक्रीडायां विजेतृपदकम् आप्नोत् एवं वा दर्शयन् तु दर्शयतु अयेन अतो त्रिपुराराज्यस्य कीर्ति सर्वासु दीक्षु प्रसारिता अस्माकं राज्यस्य भूषणमभवत् सा सत्यमेव अद्यत्वे बालिकाः सर्वेषु क्षेत्रेषु प्रविश्य नैपुण्यमापदयन्ति न केवलं निजकुलं भूषयन्ति अपि तु देशमपि अलङ्कुर्वन्ति इति प्रत्यक्षं जातम् सङ्गीते योग्यमेव तव वचनं सा त्रिपुरां प्रति प्रत्यागच्छति चेत् अहमपि मेलितुमिच्छामि अनाथालये भूत्वा अपि एवं विकासः कृतः तया सनातः अपि तथा कर्तुं न प्रभवन्ति आम् निश्चयेन गच्छामः तां मेलितुम् अभिनन्दनं कन्ये किं तव नाम कथम् अनाथालये स्थित्वा सर्वं साधितं प्रियाङ्का अहं मम मातुः आशीर्वादः तत्र सफलीजातः तस्य त्यागः मार्गदर्शनं चात्र कारणं मातुः आशीर्वादः मार्गदर्शनं च त्वं तु अत्रैव निवसति नु अर्थात् तव मातापिता न स्यात् खलु नहि नहि मम मातापिता द्वावपि स्तः तयोः जीवितकाले अपि मया अत्र निवासः क्रियते कथमेवम् इयं स्थितिः कस्मात् ईदृशीं गुणवतीं पुत्रीं कः अत्र स्थापितवान् दौर्भाग्यं खलु तयोः मदीयगृहसदस्याः मां नेच्छन्ति स्म यतोहि अहं कन्या अस्मि परकीयधनमेव ते केवलं वंशवर्धकं कूलदीपकं च वाञ्छन्ति स्म मां हन्तुमेव उद्युक्ता आसन् अन्ततः गत्वा मम माता अत्र आनीय रक्षितवती सा प्रतिदिनम् आगत्य मां पोषितवती मम मातुः आशीर्वादेन अहमत्र विजेत्री अभवम् धन्या सा माता किन्तु पिता मन्दभाग्योऽस्ति तव मातरं मेलितुमिच्छामि इयं मे माता या हृदये पाषाणं संस्थाप्य पुत्रीं विना जीवति किमुच्यते त्वया मया तु कदापि किमपि न उक्तम् किं वदेयम् भवान् अस्याः मुखदर्शनमपि नेच्छति स्म क्षन्तव्योऽहम् तदानीं मे बुद्धिः भ्रष्टा जाता आसीत् अयि पुत्री आगच्छ गृहं गच्छामः परं मया नैव आगम्यते अयम् अनाथालयः एव मदीयं गृहं मां कन्यां मत्वा परित्यक्तवान् खलु भवान् मयापि दर्शनीयमासीत् यत् पुत्रस्य अपेक्षया पुत्री अपि कस्मिन्नपि क्षेत्रे न्यूनत्वं न भजते एवं पुत्रीपुत्रयोः भेदः न करणीयः अङ्गीक्रियते मया तत् सर्वम् अनुभूतं च मत्तः दोषः जातः अधुना मम विचारः परिवर्तितः गृहं गच्छामः अयि सङ्गीते बोधयताम् अहं क्षमा प्रार्थी अस्मि प्रियङ्के अयं तव पिता अयि अधुना पितृवात्सल्यात् वञ्चिता न भवसि त्वं तव कारणात् अत्यानन्दितः अस्ति सः सत्यं भोः भवती मम गृहेषु वा वर्तते आगच्छतु स्वगृहम्
अद्य आरभ्य मम एका एव उद्घोषणा स्यात्, बालिकाः रक्षत, बालिकाः पाठयत।